नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं चैव ततो जयं मुदीरयेत्। लोमहर्षण पुत्र उग्रश्रवाः सूत पौराणिको नैमिषारण्ये शौनकस्य कुलपतेर द्वादश वार्षिके सत्रे समासीनानभ्यगच्छत् ब्रह्मर्षीन् संशितव्रतान् विनयावनतो भूत्वा कदाचित् सूतनन्दनः तमाश्रममनुप्राप्तं नैमिषारण्यवासिनः चित्रश्रोतुं कथास्तत्र परिववृस्तपस्विनः अभिवाद्य मुनिस्तांस्तु सर्वानेव कृताञ्जलिः अपृच्छत् स तपोवृद्धिं सद्भिश्चैवाभिनन्दितः अथ तेषूपविष्टेषु सर्वेष्वेव तपस्विषु निर्दिष्टमासनं भेजे विनयात् लोमहर्षणि सुखासीनं ततस्तन्तु विश्रान्तमुपलक्ष्य च अथापृच्छत् दृशिस्तत्र कश्चित् प्रस्तावयन् कथा कृत अगमयते सौते क्वचायं विहृतस्त्वया कालः कमलपत्राक्ष संशयतत् पृच्छतो मम। सूत उवाच जनमे जयस्य राजर्षे सर्पसत्रे महात्मनः समीपे पार्थिवेन्द्रस्य सम्यक् पारीक्षितस्य च कृष्णद्वैपायन प्रोक्ता सुपुण्या विविधा कथा कथिताश्चापि विधिवद्या वैशंपायनेन वै श्रुत्वाहं तां विचित्रार्था महाभारत संश्रिता बहूनि संपरिक्रम्य तीर्थान्यायतनानि च समन्तपञ्चकं नाम पुण्यं द्विजनिषेवितं गतवानस्मितं देशं युद्धं यत्राभवत् पुरा पाण्डवानां कुरूणां च सर्वेषां च महीक्षितां दिदृक्षुरागतस्तस्मात् समीपं भवतामिह आयुष्मन्तः सर्व एव ब्रह्मभूता हि मे मताः। अस्मिन् यज्ञे महाभागा सूर्यपावकवर्चसः कृताभिषेकाः शुचयः कृतजप्या हुताग्नयः भवन्त आसते स्वस्था ब्रवीमि किमहं द्विजाः।